नमस्काराः सुहृदः सर्वेषां भवतां श्रोतॄणां स्वागतम् अस्ति। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणे अद्य 50-द्विशततमः पाठः प्रारभ्यते। विगते पाठे विधातोः तत्र च प्रश्लिष्टस्य ई धातोरपि रूपाणि उक्तानि। विधातुः बहुषु अर्थेषु वर्तते। गति व्याप्ति प्रजन कान्त्यसन खादनेषु त्वेष्वेव अर्थेषु तत्र प्रश्लिष्टः ई धातुरपि गृह्यते। तदनन्तरं या प्रापणे इति धातोः रूपाणि लट् लकारम् आरभ्य लोट् लकारं यावत् निगदितानि। इदानीं लङ् लकारम् आरभ्य रूपाणि वक्तव्यानि। तत्र या धातोः लङि प्रथमपुरुषैकवचने इतिपि अडागमे अ या ति शपि शपो लुकि तेः इकारस्य इतश्च इति लोपे रूपं सिद्धं किम् आयात्। द्विवचने तसः स्थाने तामादेशे रूपं भवति आयाताम्। बहुवचने झेः झकारस्य स्थाने अन्तादेशे प्राप्ते तं बाधित्वा विकल्पेन झेः स्थाने जुसादेश विधानार्थम् अत्र सूत्रम् उपन्यस्तमस्ति। किमस्ति सूत्रं? लङः शाकटायनस्यैव। लङः इति स्थाने षष्ठी वर्तते। लङः स्थाने यः झिः तस्य झेः झेर्जुस् इति सूत्रम् अनुवृत्तमस्ति। किञ्च आतः इति सूत्रम् अनुवृत्तम्। अतः सूत्रस्यास्य अर्थो जायते आदन्तात् परस्य लङो झेर् जुस् वा। वा इत्यर्थ लाभः शाकटायनस्यैव इत्युक्त्या। आचार्य शाकटायन मतेन लङो झेर् जुस् भवति, अन्येषां मते न भवति। अतः विकल्पलाभः। तेन या धातुर्लुङि लुङः स्थाने प्रथम पुरुष बहुवचने झि प्रत्यये अडागमे अ या झि शपि शपो लुकि झेः झकारस्य झोन्तः इति प्राप्तम् अन्तादेशं बाधित्वा लङः शाकटायनस्यैव इति सूत्रं प्रवर्तते। आकारान्तो धातुः वर्तते या धातुः तस्मात् परः लङः आदेशः झिः वर्तते। तस्य झेः स्थाने विकल्पेन जुषादेशो भवति अनेन सूत्रेण। एवमेव अग्रे उच्यमानाः ये आदन्ताः धातवः सन्ति तेभ्यः सर्वत्र आदन्तात् धातोः परस्य लङः स्थाने झेर् जुस् विकल्पेन भविष्यति। जुसि कृते अ या उस् उस्य पदान्तात् इति पररूपे अयुस् इति रूपम्। ऋत्वे विसर्गे अयुः। एवं च लङि रूपाणि जातानि अयात् अयाताम् अयुः, अयाः अयातम् अयात, अयाम् अयाव अयाम। विधिलिङि तत्रापि कश्चन विशेषो नास्ति। विधिलिङि शपि शपि
कृते शपो लुग् भवति तिवादीनां प्रत्ययानां यासु डागमो भवति तत्र तकार थकारयोः सुडागमो भवति द्वयोः अपि सकारयोः लिङ्गः सलोपो अनन्त्यस्य इति लोपो भवति या इति अवशिष्यते तत्र अग्रे यः प्रत्ययः अस्ति स योज्यते आगमेन सह धातुः अस्ति या प्रत्ययः अस्ति याकार विशिष्टः तिवादिः तेन रूपाणि भवन्ति यायात् यायातां यायुः झेर्जुस् लिंगो झेर्जुस् स्यात् लुङि लकारे यायाः यायातं यायात यायां यायाव यायाम आशीर्लिंगी सकार लोपो न भवति अतः सकारः श्रूयते तशादिषु द्विवचनादिषु रूपाणि भवन्ति यायात् यायास्तां यायासुः यायाः यायास्तं यायास्त यायासं यायास्व यायास्म अत्र ग्रन्थे लङः शाकटायनस्यैव इति सूत्रवृत्तेरनन्तरम् अयुः अयान् इति रूपद्वयं लङि लकारे प्रथम पुरुष बहुवचने उक्तम् अग्रे यायात् इति समानं रूपं विधिलिङ्गि अपि आशीर्लिङ्गि अपि प्रथम पुरुषैकवचने अग्रे विधिलिङ्गि प्रथम पुरुष द्विवचने यायाताम् इति रूपं लिखितम् आशीर्लिङ्गि यायास्तां सकारः तत्र श्रूयते सर्वाणि रूपाणि अस्माभिः उक्तानि एव अग्रे लुङि लकारे लुङि लकारे या धातोः लुङि अडागमे प्रथम पुरुषैकवचने तिपि अ या ति चलि लुङि इति चलौ चलेः स्थाने चलेः सिच् इति सेजादेशः अ या स ति सिचः आर्धातुकस्य वलादेः इति यः इडागमः प्राप्तः तस्य निषेधो भवति एका च उपदेशे नुदात्तात् अनिट् धातुः वर्तते तदनन्तरम् अस्य धातोः आकारान्तत्वात् आकारान्त धातु प्रयुक्तं कार्यं भवति किं यम रम नमातां सक् च इति सूत्रेण आदन्तस्य धातोः सक् आगमो भवति कित्वात् धातोः अन्तावयवो भवति तेन धातुः जायते यास् या धातुः आदन्तः अस्ति तस्य सगागमो भवति अनुबन्धलोपे धातुः जायते यास् अडागम विशिष्टः अयास् अग्रे अस्ति सिच् सिचः इडागमोऽपि विहितः अनेन सूत्रेण यमरम नमातां सच्च धातोः सगागमो भवति सिचश्च इडागमो भवति अयास् इस् अग्रे ति तेः इकार लोपे तकारस्य अप्रिक्त संज्ञायां तस्य अप्रिक्तस्य ईडागमो भवति अस्ति सिचो प्रिक्ते तेन रूपं जातम् अयास् इस् ईत् इट इति इति सकार लोपे इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्ण दीर्घे सम्मेलने रूपं भवति अयासीत् एवमेव अन्येष्वपि प्रत्ययेषु अयासीत् अयाशिष्टाम् अयाशिषुः अयासीः अयाशिष्टम् अयाशिष्ट अयाशिषम् अयाशिष्व अयाशिष्म लृङि अयास्यत् अयास्यताम् अयास्यन् अयास्यः अयास्यतम् अयास्यत अयास्यम् अयास्याव अयास्याम एवं रूपाणि जातानि अयासीत् अयासिष्टाम् इति लुङः रूपद्वयम् उक्तं धातोः षगागमं सिचश्च इडागमं दर्शयितुम् या धातोः रूपाणि जातानि
अग्रे धातुः अस्ति वा गतिगन्धनयोः। वा धातुः वर्तते गतौ अर्थे गन्धने च अर्थे। गन्धनं नाम किम् उच्यते? गन्धनं सूचनं। सूचनं किं? सूचनं सूचना प्रदानं। स्वामिनं प्रति कस्यचित् कर्मकरादेः मिथ्या दोषारोपण कथनं सूचनं। पैशून्यं पिशूनता यह एवं करोति अन्यस्य संतं वा असंतं वा दोषं अन्यं प्रति विशेषतः अधिकारिणं प्रति कथयति येन अधिकारी तं प्रति कुप्येत, तस्य अनिष्टं कुर्यात्। एतादृशं कथनं किं भवति? सूचनं। सूचने अर्थे क्री धातोः आत्मने पदं विहितं केन सूत्रेण? गन्धनावक्षेपण सेवन साहसिक्य प्रकथनोपयोगेषु क्रियः। तत्रापि गन्धनम् इति पदं वर्तते, तत्रापि गन्धनम् इत्यस्य अयमेव अर्थः सूचनं। वा धातोः गतिः अपि अर्थः। वायुः वहति, वहति गच्छति सरति प्रवहति। किंच वा धातोः गन्धनं सूचनम् अपि अर्थः। द्वयोः अर्थयोः अयं धातुः। रूपाणि तु यथा या धातोः उक्तानि तथैव अस्यापि सर्वाणि रूपाणि भविष्यन्ति। लटि वाति वातः वान्ति, वासि वाथः वाथ, वामि वावः वामः। लिटि वबौ ववतुः वबुः, वविथ ववाथ ववतुः वव, ववौ वविव वविम। लुटि वाता वातारौ वातारः, वातासि वातास्थः वातास्थ, वातास्मि वातास्वः वातास्मः। लिटि वास्यति वास्यतः वास्यन्ति, वास्यसि वास्यतः वास्यत, वास्यामि वास्यावः वास्यामः। लोटि वातु वातात वातां वान्तु, वाहि वातात वाता वातं वात, वानि वाव वाम। लङि प्रथम पुरुष बहुवचने लङः शाकटायनस्यैव इत्यनेन झे स्थाने जुसादेश विकल्पे रूपद्वयं भविष्यति। अवात अवाताम, अवुः अवान, अवाह अवातम अवात, अवाम अवाव अवाम। विधिलिंगी वायात वायातां वायुः। वायु शब्दस्य प्रथमैकवचने सुप्रत्यय अपि वायुः। अवा धातोः लङि लकारे प्रथम पुरुष बहुवचने अपि वायुः। वायुः सुबन्तम् अपि, वायुः तिङन्तम् अपि। ते वायुः, अयं वायुः। सुबन्तम् अस्ति तर्हि अयं वायुः, वायुः वहति। तिङन्तम् अस्ति तर्हि ते वायुः, गतौ अर्थे अगच्छन्। लङः सर्वाणि रूपाणि उक्तानि। लङ्लकारस्य रूपाणि सर्वाणि उक्तानि नहीं? तर्हि उच्यताम् अवात अवाताम्, अवुः अवान्, अवाह अवातम् अवात, अवाम अवाव अवाम। विधिलिंगि वायात वायातां वायुः उक्तानि आसीत् लङः सर्वाणि रूपाणि। वायात वायातां वायुः, वायाः वायातं वायात, वायां वायाव वायाम। आशीर्लिंगी वायात वायास्तां वायासुः, वायाः वायास्तं वायास्त, वायासं वायास्व वायास्म। लुङि धातोः सगागमे सिचश्च इडागमे अवासीत अवाशिष्टाम अवाशिषुः, अवासीः अवाशिष्टम अवाशिष्ट, अवाशिषम अवाशिष्व अवाशिष्म। लृङि अवास्यत अवास्यताम अवास्यन्, अवास्यः अवास्यतम अवास्यत, अवास्यम अवास्याव
अभास्याम वागतिगन्धनयो गन्धनं सूचनम अविशेषात् रूपम किमपि नोक्तम। भा दीप्तौ, दीप्तौ अर्थे कान्तौ अर्थे अयं धातुः वर्तते। लटि भाति भातः भान्ति, भासि भातः भाथ, भामि भावः भामः। अस्माकं समाराध्यानां श्री गुरुचरणानां या अद्भुता काव्यात्मिका कृतिः वर्तते त्रिपथगा इति नामधेया। तस्यां त्रिपथगायां प्रथमे मुक्तामृते भारतवैभवं नाम गीतमस्ति। तत्र गीते बहुषु पद्येषु अन्तिमः चरणः वर्तते भाति मे भारती भारते नारतं। भाति मे भारती भारते नारतं। भाति इति भा धातोः प्रयोगः। किं छन्दः अस्ति? भाति मे भारती भारते नारतं। न स्मर्यते? स्रग्विणी, स्रग्विणी छन्दः वर्तते। लटि रूपाणि उक्तानि। लिटि बभौ बभतुः बभुः बभिथ बभाथ बभथुः बभ बभौ बभिव बभिम। लुटि भाता भातारौ भातारः भातासि भातास्थ भातास्थ भातास्मि भातास्वः भातास्मः। लिटि भास्यति भास्यतः भास्यन्ति भास्यसि भास्यतः भास्यथ भास्यामि भास्यावः भास्यामः। लोटि भातु भातात् भातां भान्तु भाहि भातात् भातं भात भानि भाव भाम। हिंदी भाषायां भात भवति पक्वम ओदनम भात अपक्वम तंडुलः अपक्वम ओदनम भवति भात भक्तम। हिंदी भाषायां भात, संस्कृत भाषायां तु भक्तम। किं भवति? विवाह विवाह समये भातप्रदानं भवति। मातुलपक्षतः कन्यायाः विवाह समये भातप्रदानं। तत्र भात शब्दस्य अयं भक्तम् एव अर्थः, भक्तम् एव अर्थः। अच्छा, उभाभ्यां पक्षाभ्यां वरपक्षेपि भातदानं वरस्य मातुलः ददाति, कन्यापक्षे कन्यायाः मातुलः ददाति भातप्रदानं। भात नाम वर्तते। तत्र बहूनि वस्तूनि उपकरणानि आभूषणादीनि वस्त्रादीनि दीयन्ते यथा यथं भवति। कस्मिन् लकारे रूपाणि उक्तानि? भात इति रूपं लोटि लकारे मध्यमपुरुष बहुवचने। लोटि रूपाणि उक्तानि भानि भाव भाम। लङि अभात अभाताम अभुः अभान् अभात अभाः अभातम अभात अभाम अभाव अभाम। अभावोऽपि आगतः अभाव, विसर्गरहितः अभाव अभाव। विधिलिंगी भायात् भायाताम भायुः भायाः भायातम भायात भायां भायाव भायाम। आशीर्लिंगी भायात् भायास्ताम भायासुः भायाः भायास्तम भायास्त भायासम भायास्व भायास्म। लुङि अभासीत अभाशिष्टाम अभाशिषुः अभासी अभाशिष्टम अभाशिष्ट अभाशिषम अभाशिष्व अभाशिष्म। लृङि अभास्यत अभास्यताम अभास्यन् अभास्यः अभास्यतम अभास्यत अभास्यम अभास्याव अभास्याम। अग्रे वर्तते ष्णा शौचे।
शौचे पवित्रीकरणे स्नानेन शरीरस्य शुद्धिः क्रियते। शुद्ध्यति शरीरं केन? स्नानेन। तत्र स्नाने अर्थे अयं स्ना धातुः वर्तते। शोपदेशः अस्ति धात्वादेः सहसः मूर्धन्यषकारस्य दन्त्यादेशो भवति। षकारनिवृत्तौ तन्निमित्तकम् ष्टुत्वम् अपि निवर्तते। तर्हि धातुरूपं जायते स्ना। अस्य रूपाणि लटि स्नाति स्नातः स्नान्ति स्नासि स्नाथः स्नाथ स्नामि स्नावः स्नामः। लिटि सस्नौ सस्नतुः सस्नुः सस्निथ सस्नाथ सस्नथु सस्न सस्नौ सस्निव सस्निम। लुटि स्नाता स्नातारौ स्नातारः स्नातासि स्नातास्था स्नातास्थ स्नातास्मि स्नातास्व स्नातास्मः। दृष्टि स्नास्यति स्नास्यतः स्नास्यन्ति स्नास्यसि स्नास्यतः स्नास्यतः स्नास्यामि स्नास्यावः स्नास्यामः। लोटि स्नातु स्नातात स्नातां स्नान्तु स्नाहि स्नातात स्नातं स्नात स्नानानि स्नानानि स्नानाव स्नानाव। स्ना धातुः वर्तते तत्र न वर्तते। नि मेर्निः इति निः वर्तते। आडागमेर् सवर्ण दीर्घे स्नानानि स्नानानि स्नानाव स्नाना स्नानानि स्नाव स्नाव स्नाम। तत्र तु द्वितीयः निशब्दः नास्ति। एकवचने एव नकारद्वयं वर्तते। स्ना स्नानि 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 स्नाव स्नाम एवं विधानि रूपाणि। स्नानानि इति अशुद्धम् उक्तं। स्नानि स्नाव स्नाम। लङि अस्नात् अस्नाताम् अस्नुः अस्नान् अस्नाः अस्नातम् अस्नात अस्नाम् अस्नाव अस्नाम। विधिलिङि स्नायात् स्नायातां स्नायुः स्नायाः स्नायातं स्नायात स्नायां स्नायाव स्नायाम। आशीर्लिङि अत्र विशेषः अस्ति। कः विशेषः? आशीर्लिङि कः विशेषः? स्ना धातुः संयोगादिः वर्तते। तेन वान्यस्य संयोगादेः इति सूत्रेण विकल्पेन धातोः आकारस्य एकारादेशो भवति। भूमास्थादीनां तु नित्यं भवति। हेर्लिङि इति सूत्रेण भूमास्थादि भिन्नाः ये संयोगादयः आकारान्ताः धातवः सन्ति तेषां विकल्पेन एत्वं भवति वान्यस्य संयोगादेः इति सूत्रेण। तेन एत्वपक्षे स्नेयात् स्नेयास्तां स्नेयासु स्नेयाः स्नेयास्तं स्नेयास्त स्नेयासं स्नेयास्व स्नेयास्म। एत्वाभावपक्षे स्नायात् स्नायास्तां स्नायासु स्नायाः स्नायास्तं स्नायास्त स्नायासं स्नायास्व स्नायास्म। लुङि अस्नासीत् अस्नाशिष्टाम् अस्नाशिषुः अस्नाशीः अस्नाशिष्टम् अस्नाशिष्ट अस्नाशिषम् अस्नाशिष्व अस्नाशिष्म। दृङि अस्नास्यत् अस्नास्यताम् अस्नास्यन् अस्नास्यः अस्नास्यतम् अस्नास्यत अस्नास्यम् अस्नास्याव अस्नास्याम। अभवत्। अत्रैव पाठविरामो धीयते। ओम शांति शांति शांति।